पञ्चमः पाठः आहिमाचलम्। एतौ कौ एतयोः जीवनाभिलाषः कः? मोहनः विजया च चायापणे कार्यानन्तरं स्वाभिलाषपूर्तीकरणाय आविश्वं यात्रां कृत्वा सफलं जीवनं यापयतः। सञ्चाराः जीवनवीक्षणं परिवर्तयन्ति। महात्मानः यात्राभिः स्वानुभवैः च जीवनस्य सफलतां प्रापुः। एवं यात्रया स्ववीक्षणे परिवर्तनं प्राप्तवान् एकः महानुभावः भारते आसीत्। तस्य एकं यात्रानुभवम् अत्र पश्यामः। कश्चन बालः बाल्यकाले पित्रा सह यात्रां करोति स्म। एकदा कोल्कत्तातः भोल्पुरं, ततः अमृतसरं, ततः हिमालयं च अगच्छत्। हिमालये हिमपूर्णानि महाशृङ्गाणि, गजसदृशाः शिलाः, पर्वतसमूहः, अम्बरचुम्बिनः महावृक्षाः, लताः, वनपुष्पाणि, चित्रशलभाः च दृश्यन्ते स्म। अहो, सुगन्धपूरितः मन्दपवनः, स्वप्नसमानोऽयं प्रदेशः। तानि दृश्यानि बालस्य रवीन्द्रस्य मनः आकर्षति स्म। सः प्रतिदिनं प्रभाते उत्थाय पित्रा साकं प्रभातसञ्चाराय गच्छति स्म। यद्यपि अतिशैत्यम् आसीत्, तथापि नदीजले स्नानाय पिता तं प्रेरयति स्म। यात्रावेलायां पिता संस्कृतम्, आङ्ग्लं, ज्योतिषं च तम् अपाठयत्। ततः सः सिद्धरूपाणि काव्यानि च अवाचयत्। कालिदासकाव्यानाम् अनुपमसौन्दर्यं तम् आचकर्ष। सत्यकथनाय पिता बालकं सर्वदा प्रेरयति स्म। गृहस्थजीवनं कथमिति सः अबोधयत्। सः महानुभावः भवति विश्वप्रसिद्धः महाकविः रवीन्द्रनाथ टागोर्।